नमस्कार। संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व पाठों में हमने वर्तमान काल में कर्तरी, कर्मणि और भावे प्रयोग के बारे में जानकारी प्राप्त की। इस पाठ में उसी का अनुवर्तन करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे वर्तमानकाले कर्तरि, कर्मणि, भावे प्रयोगान् ज्ञातवन्तः। अस्मिन् अवसरे तान् पुनः स्मरामः, क्रमशः अन्यस्य अभ्यासं कुर्मः। अत्र कश्चन अभ्यासः अस्ति। पश्यन्तु, एतानि वाक्यानि कर्तरि प्रयोगे सन्ति। भवन्तः कर्मणि प्रयोगे परिवर्त्य पुनः वदन्तु। अहं वाक्यं वदामि, अनन्तरं परिवर्त्य वदन्तु। भक्तः देवं पूजयति। भक्तेन देवः पूज्यते। नेता राजधर्मान् पालयति। नेत्रा राजधर्माः पाल्यन्ते। राजा जनान् रक्षति। राज्ञा जनाः रक्ष्यन्ते। कर्मचारिणः कर्म कुर्वन्ति। कर्मचारिभिः कर्म क्रियते। कर्मचारिभिः कर्म क्रियते। वदन्तु। कर्मचारिभिः कर्म क्रियते। विद्यार्थिनः गुरून् पूजयन्ति। विद्यार्थिभिः गुरवः पूज्यन्ते। अप्सराः इन्द्रं तोषयति। अप्सरसा इन्द्रः तोष्यते। नागरिकाः कर्तव्यानि आचरन्ति। नागरिकैः कर्तव्यानि आचर्यन्ते। जनाः व्यवहारं कुर्वन्ति। जनैः व्यवहारः क्रियते। सर्वे भोजनम् आस्वदन्ते। सर्वैः भोजनम् आस्वद्यते। विद्वांसः अध्यापनं कुर्वन्ति। विद्वद्भिः अध्यापनं क्रियते। छात्राः विषयं जानन्ति। छात्रैः विषयः ज्ञायते। रुग्णः औषधं सेवते। ऋग्वेद औषधं सेव्यते। समीचीनं। भवन्तः सम्यक् जानन्ति। कर्तरी प्रयोग से कर्मणि प्रयोग का परिवर्तन का अभ्यास आपने देखा। आत्मनेपदीनां धातूनामपि कर्मणि प्रयोगे भावे प्रयोगे च एवमेव रूपाणि भवन्ति। यथा कंपते, कंप्यते, सेवते, सेव्यते। अहम् इदानीं कानिचन क्रियापदानि वदामि, भवन्तः परिवर्तयन्तु। वदन्ति वा? आम्, वदामः। एधते, एध्यते, वन्दते, वन्द्यते, शोभते, शोभ्यते, स्पर्धते, स्पर्ध्यते, राजते, राज्यते, लज्जते, लज्यते, मन्यते, मन्यते इत्येव रूपं भवति। अत्र कश्चन अभ्यासः अस्ति। अत्र आत्मनेपदिनः धातवः एव सन्ति। भवन्तः उदाहरणवाक्यानुगुणं परिवर्त्य भावे प्रयोगे वदन्तु। यथा मूकः भाष् इति अस्ति। भवन्तः वदन्तु। मूकेन न भाष्यते। मानवः उड्डी। मानवेन न उड्डीयते। पंगुः धाव। पंगुना न धावते। निद्रितः गम। निद्रितेन न गम्यते। शिला कंप। शिलया न कंप्यते। पशुः हस्। पशुना न हस्यते।
शिलामय मुकुलं विकस् शिलामय मुकुलेन न विकस्यते व्याघ्रमूर्तिः गर्ज व्याघ्रमूर्त्या न गर्ज्यते अपटुः नृत् अपटुना न नृत्यते वीरः पलाय् वीरेण न पलायते। समीचीनम्। अब तक जो आपने अभ्यास देखा उसमें तो कर्तरी प्रयोग से भावे प्रयोग में परिवर्तन था। एतादृशानि वाक्यानि भवन्तः वदन्ति वा? अस्तु वदामः। भवान् आरम्भं करोतु। दृष्टया न लज्जते दुर्दिने चन्द्रेण न प्रकाश्यते। समीचीनम्। सभायां दुर्जनेन न शोभ्यते सद्यकाले तेन न म्रियते एतया न स्मयते मया कदापि न रुद्यते अहङ्कारिणा न भाष्यते धीरेण न पलायते तेन हारेण विना न शोभ्यते हारे एतेन मणिना न प्रकाश्यते अवकाशदिने मया विद्यालये न स्थीयते गर्मकाले सस्येन न एध्यते। समीचीनम्। भवन्तः भावे प्रयोगे अपि निपुणाः सञ्जाताः। इदानीं लृटि कथं रूपाणि भवन्ति, कर्मणि भावे च कथं प्रयोगः करणीयः इति जानीमः। एतानि रूपाणि लृटि परस्मैपदिनां रूपाणि। एतेषाम् अपि कर्मणि प्रयोगे भावे प्रयोगे च रूपाणि भवन्ति, किन्तु अधिकः भेदः न भवति। यथा पठिष्यति, पठिष्यते, लेखिष्यति, लेखिष्यते, दास्यति कर्तरि रूपं, दास्यते इति कर्मणि प्रयोगे रूपं भवति। एतेषां वाक्ये प्रयोगः कथं भवति इति चेत् ग्रन्थं लेखिष्यति, कविः ग्रन्थं लेखिष्यति, कविना ग्रन्थः लेखिष्यते। छात्रः पाठं पठिष्यति, छात्रेण पाठः पठिष्यते। धनिकः वस्त्रं दास्यति, धनिकेन वस्त्रं दास्यते। एवं दास्यते, लेखिष्यते, पठिष्यते इति कर्मणि रूपाणि सन्ति। अहमिदानीं कर्तरि वाक्यानि वदामि, भवन्तः कर्मणि तानि परिवर्त्य वदन्तु। यथा कविः काव्यं पठिष्यति, कविना काव्यं पठिष्यते। पंडितः वेदं ज्ञास्यति, पंडितेन वेदः ज्ञास्यते। समीचीनं। ज्ञास्यति, ज्ञास्यते। बालकः चित्रं द्रक्ष्यति, बालकेन चित्रं द्रक्ष्यते। माता पाकं पक्ष्यति, मात्रा पाकं पक्ष्यते। मात्रा पाकः
पक्ष्यते। वदन्तु। मात्रा पाकः पक्ष्यते। सेवकः भारं नेष्यति। सेवकेन भारः नेष्यते। ग्रन्थकारः लेखनीं क्रेष्यति। ग्रन्थकारेण लेखनी क्रेष्यते। तन्तुवायः वस्त्रं नेष्यति। तन्तुवायेन वस्त्रं नेष्यते। सेवकः कार्याणि करिष्यति। सेवकेन कार्याणि करिष्यन्ते। करिष्यन्ते। पुनः वदन्तु। सेवकेन कार्याणि करिष्यन्ते। वृद्धः पत्रिकाः पठिष्यति। वृद्धेन पत्रिकाः पठिष्यन्ते। सः धनं चोरयिष्यति। तेन धनं चोरयिष्यते। सा रूप्यकाणि गणयिष्यति। तया रूप्यकाणि गणयिष्यन्ते। एषः अध्ययनं करिष्यति। एतेन अध्ययनं करिष्यते। गायकः सङ्गीतं श्रोष्यति। गायकेन सङ्गीतं श्रोष्यते। सा पत्राणि लेखिष्यति। तया पत्राणि लेखिष्यन्ते। शिक्षकः पाठान् पाठयिष्यति। शिक्षकेन पाठाः पाठयिष्यन्ते। समीचीनम्। इदानीं भवन्तः लृटि वाक्यानि वदन्तु। कर्मणि प्रयोगे एव। भवान् वदतु। रक्षकेन शत्रवः जेष्यन्ते। पित्रा पुत्रः नेष्यते। कन्याभिः पुष्पाणि चेष्यन्ते। मया देवः नौष्यते। अधिकारिणा कर्मकराः नियोजयिष्यन्ते। धर्मेण पापं चेत्स्यते। श्रोतृभिः कथां श्रोष्यते। श्रोतृभिः कथा श्रोष्यते। श्रोतृभिः कथा श्रोष्यते। महिलया आभूषणानि क्रेष्यन्ते। छात्रैः प्रश्नाः प्रक्ष्यन्ते। त्वया फलानि खादिष्यन्ते। तेन लेखन्यः स्थापयिष्यन्ते। अस्माभिः श्लोकाः पठिष्यन्ते। समीचीनम्। इदानीम् अन्यमेकम् अभ्यासं कुर्मः। भवत्सु एकैकेन अपि अग्रे किं करिष्यते इति वदन्तु। भवान् वदतु। मया संस्कृतसेवा करिष्यते। मया संशोधनं करिष्यते। मया नाटकानि रचयिष्यन्ते। मया काव्यानि लेखिष्यन्ते। मया समाजसेवा करिष्यते। मया विदेशाः गमिष्यन्ते। मया वैद्यकीयं पठिष्यते। उत्तमम्। भवद्भिः अन्यविध अभ्यासाः अग्रे करिष्यन्ते। कर्तरी, कर्मणि और भावी प्रयोग जैसे लट लकार में होते हैं वैसे ही अन्य लकारों में भी होते हैं। वयमिदानीम् एकं सुभाषितं शृणुमः। नात्युच्च शिखरो मेरुः, नात्युच्च शिखरो मेरुः, नातिनीचं रसातलम्, व्यवसाय द्वितीयानाम्
नाप्यपारो महोदधिः नाप्यपारो महोदधिः नात्युच्चशिखरो मेरुः नातिनीचं रसातलम् व्यवसाय द्वितीयानां नाप्यपारो महोदधिः नाप्यपारो महोदधिः नात्युच्च शिखरो मेरुः नात्युच्च शिखरो मेरुः नातिनीचं रसातलम् व्यवसाय द्वितीयानां नाप्यपारो महोदधिः नाप्यपारो महोदधिः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। उद्यमशीलानां किमपि असाध्यं नैव भवति। उद्यमशीलाः यत्किमपि साधयितुं प्रभवन्ति एव। तेषां दृष्ट्या मेरुः पर्वतः अपि अत्युच्चः न, रसातलम् अपि अगम्यम् अतिनीचं च न, समुद्रः अपि अपारः न। एवं मेरोः आरोहणं, रसातलगमनं, समुद्रतरणं चापि एते कर्तुं शक्नुवन्ति एव। सुभाषित का अर्थ, जो व्यक्ति उद्यमशील होता है उसके लिए मेरु पर्वत भी अत्युच्च नहीं होता, रसातल भी अगम्य या अति नीच नहीं होता, महासमुद्र भी अपार नहीं होता। कहने का तात्पर्य यह है कि उद्यमशील व्यक्ति कुछ भी कर सकता है। पूर्वकाले गुरवः शिष्यान् बोधयितुं तेभ्यः गुरुदक्षिणां प्राप्तुं वा बहुविधाः परीक्षाः कुर्वन्ति स्म। एवं कस्यचित् गुरोः सकाशात् कश्चन शिष्यः चतस्रः विद्यां प्राप्तवान्, बहुधा ख्यातिं च सम्पादितवान्। एवं सति कदाचित् गुरुः तेन पृष्टः, गुरुदक्षिणा का इति। तदा गुरुः उक्तवान्, मत्तः चतस्रः विद्याः प्राप्तवान्, अतः उच्छिष्टं, वान्तं, काकविष्टातः आगतं, शवस्योपरि आच्छादितं वस्त्रं चेति 4 वस्तूनि आनीय ददातु इति उक्तवान्। तदा गुरुणा उक्तानि एतानि 4 अपि अपवित्राणि। तथापि अस्य अन्तरार्थः कोऽपि स्यात् इति चिन्तितवान् शिष्यः। गुरुदक्षिणां दातुं कश्चन कालः आवश्यकः इत्युक्त्वा गुरोः अनुज्ञां प्राप्य तेषाम् अन्वेषणाय प्रस्थितवान्। सः सर्वत्र अटन् अन्यस्य गुरोः आश्रमं प्राप्तवान्। गुरुः जपानुष्ठानं समाप्य गां दोग्धुं वत्सं मोचितवान्। आश्चर्यं नाम, एकत्र वत्सः क्षीरं पिबति, अपरत्र गुरुः गां दोग्धि स्म। ऊधः अक्षालयता एव गुरुणा कृतं दुग्धदोहनं दृष्ट्वा एषः शिष्यः ज्ञातवान् यत् उच्छिष्टं नाम गोक्षीरम् इति। यतः वत्सः उच्छिष्टं करोति स्म। अनन्तरदिने एषः शिष्यः सुगन्धपुष्पवाटिकायां विहरन् आसीत्। भ्रमराः पुष्पात् पुष्पं भ्रमन्तः मधुकोशे मधु पूरयन्ति स्म। एतत् सर्वं दृष्ट्वा शिष्यः ज्ञातवान् यत्
वान्तं नाम मधु इति। तत् मधु स्वीकृत्य एव जनाः पवित्रम् इति मत्वा पूजने उपयोगं कुर्वन्ति। अन्यस्मिन् दिने सः शिष्यः अश्वत्थवृक्षस्य अधः विश्रान्तिं स्वीकुर्वन् आसीत्। वृक्षस्य उपरि काकः अश्वत्थफलभक्षणं करोति स्म। काकानां विष्टायाम् अश्वत्थबीजानि च दृष्टवान्। सर्वे मानवाः अश्वत्थवृक्षं विष्णुं भावयन्ति, तथापि विशिष्टतया तं कोऽपि न वपति। काकविष्टातः पतितेभ्यः बीजेभ्यः अश्वत्थवृक्षः जायते, तथापि सः पवित्रः। एवं शिष्यः तृतीयम् अपि वस्तु ज्ञातवान्। अनन्तरं तेन कश्चन चित्रपतङ्गः दृष्टः। तस्य पूर्वजन्म चिन्तयता तेन पट्टकीटः स्मृतः। एषः स्वनिद्रावस्थायाः पूर्वं कौशेयतन्तुभिः नीडं विरचय्य निद्रां प्राप्नोति। तं नीडं बाष्पेण क्वथयित्वा कौशेयतन्तुं स्वीकृत्य जनाः वस्त्राणि निर्मान्ति। एतत् दृष्ट्वा सः ज्ञातवान् यत् कौशेयवस्त्रमेव शववस्त्रम् इति। एतानि 4 वस्तूनि अपि नीत्वा गुरवे समर्पितवान्। कथायाः अर्थं ज्ञातवन्तः खलु? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यही समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक के लिए धन्यवाद।